श्रीमद् वाल्मीकि रामायणं किष्किंधाकांडं चतुश्चत्वारिंशः सर्गः। सुग्रीवेण पूर्व पराक्रमं प्रशंस्य सीतान्वेषणस्य विशेष निर्वहणे हनुमति समुद्दिष्टे तद्यापारोनान्वेषणस्य विशेषबरं तस्मिन् मन्वानो रामः स्वनामाङ्कितमङ्गुलीयकम् अभिज्ञानत्वेन सीताप्रत्यायनार्थं हनुमते दिदेश। गृहीत नियोगो मारुतिः श्रीरामचरणाव अभिवन्द्य कपिवाहिन्या समं प्रतस्ते। विशेषेण तु सुग्रीवो हनुमत्यर्थमुक्तवान् सहितस्मिन् हरिश्रेष्ठे निश्चितार्थोऽर्थ साधने अब्रवीत् च हनुमन्तं विक्रान्तम् अनिलात्मजम्। सुग्रीवः परमप्रीतः प्रभुः सर्ववनौकसां न भूमौ नान्तरिक्षे वा नाम्बरे नामरालये नाप्सु वा गतिसङ्गं ते पश्यामि हरिपुङ्गव। सासुरा सह गन्धर्वाः सनागनरदेवताः विदिता सर्वलोकास्ते ससागरधराधराः। गतिर्वेगश्च तेजश्च लाघवं च महाकपे पितुस्ते सदृशं वीर मारुतस्य महौजसः। तेजसा वापिते भूतं न समं भुवि विद्यते तद्यता लभ्यते सीता तत्त्वमेवो वेवानु चिन्तय। त्यक्त्येव हनुमन्नस्ति बलं बुद्धिः पराक्रमः देशकालानुवृत्तिश्च नयश्च नयपण्डित। ततः कार्यसमासङ्गम् अवगम्य हनुमति विदित्वा हनुमन्तं च चिन्तयामास राघवः। सर्वथा निश्चितार्थोऽयं हनुमति हरीश्वरः निश्चितार्थतरश्चापि हनुमान् कार्य साधने। तदेव प्रस्थितस्यास्य परिज्ञातस्य कर्मभिः भर्त्रा परिगृहीतस्य ध्रुवः कार्यफलोदयः। तं समीक्ष्य महातेजा व्यवसायोत्तरं हरिं कृतार्थैव संहृष्टः प्रहृष्टेन्द्रियमानसः। ददौ यस्य ततः प्रीतः स्वनामाङ्कोपशोभितम् अङ्गुलीयमभिज्ञानं राजपुत्र्या परन्तपः। अनेन त्वां हरिश्रेष्ठ चिन्नेन जनकात्मजा मत्सकाशात् अनुप्राप्तम् अनुदिग्ना अनुपश्यति। व्यवसायश्च ते वीर सत्त्वयुक्तश्च विक्रमः सुग्रीवस्य च सन्देशः सिद्धिं कथयतीव मे तद्गृह्य हरिश्रेष्ठः कृत्वा मूर्ध्नि कृताञ्जलिः। वन्दित्वा चरणौ चैव प्रस्थितः प्लवगर्षभः सतत् प्रकर्षन् हरिणां महद्बलं बभूव वीरः पवनात्मजः कपिः। गताम्बदेव्योम्नि विशुद्धमण्डलः शशीव नक्षत्रगणोपशोभितः अतिबलमाश्रितस्तवाहं हरिवरविक्रमैरल्पैः पवनसुत यतादिगम्यते सा जनकसुता हनुमंस्तता कुरुष्व। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे चतुश्चत्वारिंशः सर्गः।